गणेशपुराणं क्रीडाखण्ड एकचत्वारिंशोऽध्यायः। दुरासदस्य पराजयः। क उवाच एवं प्रशंसितो देव्या देवश्च स विनायकः उवाच पार्वतीं प्रीत्या प्रणिपत्ये मुदायुतः। गणेश उवाच देवानां सर्वलोकानां कर्तुं पालनमुत्तमम् दुरासदं निहन्तुं च हर्तुं भूभारमेव च मातस्त्वां सेवितुं धर्मं कर्तुं कर्म च वैदिकम् अवतीर्णोऽस्मि सर्वज्ञे यद्ब्रवीमि करोमि तत्। एवं ब्रुवति विघ्नेशे सुरा सर्वे तमुचिरे पुनस्तुत्वा च नत्वा च जगत्कारणकारणम् रजांसि विममिद्भूमेरुडुणीमिहिका अपि जानीयात् स गुणांस्तेयो विममित्सागरे जलम्। धन्यं चक्षुर्हि देवानां यद्दृष्टौ चरणौ विभो इदानीं नो गतं दुःखं प्राप्तं च स्वस्वकं पदम्। दुरासदं हरस्वैनं भूभारं चाकिलेश्वर। क उवाच इति देववच श्रुत्वा जहास स विनायकः ओचे सर्वं करिष्यामि दशायुधधर प्रभुः। एवमुक्त्वा सुरान् देवो हर्षगद्गदया गिरा सिंहारूढो ययो शीघ्रं पुरीं वाराणसीं तदा तमन्वयोर्देवगणा गिरिजा गिरीशोऽपि च ज्ञात्वा दुरासदो दैत्यो विनायकमुपगतम्। देवसेनायुतं वीरो निर्ययो नगरात् बहिः दृष्ट्वा सेनां तु दैत्यस्य समात्यां सायुधां दृढाम् नानाविधायुधवतीं गर्जन्तीं घनवन्मुहुः गुहा विदारयन् सर्वाः स जगर्ज विनायकः। उवाच तं महादैत्यं भ्रान्तोऽस्यद्यापि रेखथम् त्वया बलादेवगणा निर्जिताश्व मयि भुजः मुनयो धिक्कृता सर्वे तदाहं नाभवं खला। निर्भयेन त्वया दोषा बहवः सञ्चिता पुरा तेषां फलमिदानीं त्वं गणेशात् प्राप्तुमर्हसि। उपद्रुतास्त्वया लोकास्त्रैलोक्यवासिनोऽखिलाः तदर्थमवतीर्णोऽहम् उद्धर्तुं त्वां भुवोभरम्। शरणं याहि रे त्यक्त्वा मानं लज्जां सुदुस्त्यज यासि सङ्ग्रामशिरसि चेदिदानीं मरिष्यसि। शिवप्राप्तवरात् सर्वं त्रैलोक्यं पीडितं त्वया एवमुक्त्वा दुष्टबुद्धिं गणेशो रणसम्भ्रमः
परशुं तोलयामास ज्वालामाला सुशोभितम् आच्छाद्य भास्करं क्षोभात् प्रलयानलसन्निभः जवेन हृदये तस्य त्यक्त्वा शस्त्रं कृतान्तवत् परशुना हतस्तस्य रोमापि न चचालः क्रोधसंरक्तनयन उदत्तिष्ठद्ग्रहसन्निव त्रैलोक्यं तमोवाचात् देवदेवं दुरासदः न देवराजो वा दिक्पाला वा न मे परः यातास्त्वं तु कथं यातो बालभावात् व्रजाधुना न बिभेम्यन्त कान्मूढ किमर्थं मर्तुमिच्छसि एवमुक्त्वा ततः कोशान् निष्कास्यासिं महोज्ज्वलम् क्षुरधारं यदाघाताद् अध्रयश्चूर्णतां ययुः दैत्यस्तेनाहनद्देवम् अङ्कुशेन न्यवारयत् सोऽसि परशुघातेन शतधा खण्डितोपतत् भग्नासिर्मल्लयुद्धाय ययौ दैत्यो महाबलः त्यक्त्वा युधानि देवोऽपि बभ्रुधे तादृशबलात् तत युद्धं तयोरासीत् तुमुलं रोमहर्षणम् बाहुभ्यां कोर्पराभ्यां च मुष्टिभ्यां तौ प्रजघ्नतुः पादाभ्यां जानुभ्यां पृष्ठाभ्यां च निजघ्नतुः उड्डीयपेततुर्देहे पर्यायेण महास्वना पार्ष्णिघातान् प्रकुर्वन्तौ घातान् कूर्परयोरपि सक्थ्नोश्च जानुघातांस्तौ स्कन्धाघातान् परस्परम् लुलुण्टत्तुरुधरण्यां तौ धूलिधूसरितौ भृशम् परस्परं जयन्तौ च लपन्तौ साधु साध्विति एवं बहुदिनं युद्धं दृष्ट्वा देवा विसिस्मिरे चेतसा बहुलज्जन्तो ज्ञात्वा सामर्थ्यमस्यः ततो विनायको मुष्टिं ललाटे दृढमाहनात् स्फुटितं मुखमस्याशु धरण्यां पतितस्यः द्विमुहूर्तं निपतितो वज्राहत इवाचलः सकथञ्चित् प्रबुद्धो भूत् त्यक्त्वा मूर्च्छां चिरागतम् तदात्मानम् अशक्तं स मनुते स्म भृशातुरः आययौ सैन्यमध्ये स दिनान्ते स विनायकः य इदं शृणुयात् युद्धं युद्धकाल उपस्थिते स जयं प्राप्नुयान्मर्त्यो यथा देवो विनायकः स जयं प्राप्नुयान्मर्त्यो यथा देवो विनायकः इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 41 अध्यायः।